बीप्सायां कश्च स्वतन्त्रः। तो यथा आत्मनः स्वातन्त्र्यं देवेन अवभास्यते, स्वतन्त्रोऽहम् इति स्वातन्त्र्यशक्तिम् अवलम्ब्य स्वातन्त्र्यशक्तिशबलः परमेश्वर अहं स्वतन्त्रः इति यथा जानाति, तथैव तस्यैव परमेश्वरस्य स्वसृष्टे भावांशे स्वरूपात्मनि पारतन्त्र्य अवभासः अपि तेनैव अवभास्यते। नो चेत् अहं परतन्त्र इति कस्यापि प्रमा न भवितव्यः। जी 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 जी। तो अत्र केचन अत्र वेदान्तिभिः यथा उच्यते, स्वप्रकाश स्वप्रकाश परमात्मना एव साक्षिरूपेण सर्वं भास्यते, यद् ज्ञातं यद् अज्ञातं सर्वमपि तेनैव भास्यते। किन्तु तत्र जीवस्य परिचिन्नत्वात्, किञ्चित् ज्ञत्वात्, किञ्चित् कर्तृत्वात् जीवस्य यत् पारतन्त्र्यम्, अहं परतन्त्रः, अहं परतन्त्रः इति जीवः आत्मनः पारतन्त्र्यं यत् जानाति, तच्च परमेश्वरस्य स्वप्रकाशात्मनः तत्तदाकृत्य स्वारेण तत्तदाकृत्या एव जानाति। परमेश्वरस्य स्वप्रकाशात्मकत्वेनैव जीवः बद्धः, अहं बद्धः इति जानाति। जी जी इत्येवस्य मालिनी विजयवार्तिके इत्येव एतावता अभिप्रेतं। स्वातन्त्र्ये पारतन्त्र्ये च नान्यतलक्षणम् उच्यते। स्वतन्त्रः परमेश्वरः येषां मते परमेश्वर एव परतन्त्रः, स एव स्वेच्छया। यथा कश्चित् राजा राजरूपेण भिक्षु च भिक्षुरूपेण भिक्षुकः। एवमेव अत्रापि स्वामिचरण एकजीववादे स्वयमेव परमात्मा स्व अविद्यया संसरति, स्वयमेव मुच्यते, एक एव किन्तु तत्र स्वातन्त्र्ये पारतन्त्र्ये च अन्यतलक्षणं नास्ति आगमे। पारतन्त्र्यम् अपि स एव परमेश्वरः, स्वतन्त्रः परमेश्वरः पारतन्त्र्यं कलयति। यथा शिवदृष्टि इत्यस्मिन् अभेदेपि अभेदे सति अपि भेदः कथं कल्पयति, तत् स्वप्रभावेनैव कल्पयति। एवम् इहापि ऊहनीयं सर्वस्वतन्त्रः यदि परमेश्वरः स्वतन्त्रः, स्वातन्त्र्यं हि नाम कर्तुं वकर्तुं अन्यथा कर्तुं सामर्थ्यं। तथा आत्मनि पारतन्त्र्यं कल्पयितुं किम् असमर्थः? आत्मनि पारतन्त्र्यं कल्पयितुं शैलूषादिवत् आत्मनि पारतन्त्र्यं कल्पयितुम् अपि स स्वतन्त्रः। पारतन्त्र्यस्य आभासः परमेश्वरस्य स्वातन्त्र्यम् एव खलु। तस्य रूपग्रहणे न प्रकाशः प्रकाशते, तथा बाह्यो भावांशः स्वयं नैव प्रकाशते। तो अस्य रूपग्रहणे प्रकाशः न प्रकाशते, तथा ही बाह्यो भावांशः स्वयं नैष प्रकाशते। ज्ञानमर्थ ये बाह्य भावांशः विषेन्द्रिय सन्निकर्षजन्यानाम् अत्र सामान्य चैतन्यं विशिष्ट चैतन्यं यथा वेदांतेषु ऊह भवति, तद्वत् ज्ञानमर्थ प्रकाशात्मा तच्च अनाभातमेव हि तस्यापि समवायव्यात्मा नैव भाति स्वरूपतः। ननु जातं यदि ज्ञानम् अर्थस्यासौ प्रकाशता शक्तिर्धर्मो यदि प्राप्तं सार्वज्ञं विश्वमण्डले अन्यदेवाथ तत्किंचित् प्रकाशत्वादि अभिशब्दितं तन्मेय मात्रमानेषु नैव कुत्रापि संगतिम्। ये एतावता आत्मनः बाह्यप्रकाशानां रूपग्रहणे प्रकाशः, तदस्य रूपग्रहणे प्रकाशः न प्रकाशते। बाह्य अंशे भावांशः एषः स्वयं न प्रकाशते। ज्ञानमर्थ प्रकाशात्मा तच्च अनाभातमेव हि तस्यापि समवायु नैव भाति स्वरूपतः। तदीय करणं नेत्र प्रभृत्यपि न भासते, आलोकादेव विज्ञानाद् ऋतेनैवाव भासनाम्। आलोकादेश्य विज्ञानादृते नेत्र प्रभृत्यपि न भासते। ये यः अस्य दृष्टान्तः आसीत् मन्नेत्रं नेत्रम् इत्यादि रीत्या हेमलता स्वभर्तारं ज्ञापयति आचार्य नेत्रं। तो मन्नेत्रं नेत्रद्वारा सर्वो जनः रूपादिग्रहणं करोति, किन्तु रूपं दृश्यं लोचनं दृक् तदृश्यं दृक् मानस इति प्रमा केषाञ्चित् एव भवति।
जी जी ये दृग्दृश्यविवेकः अधीतं ते जानन्ति यत् लोचनम् अपि दृश्यम्। जी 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 साधारणतया जी साधारणतया नेत्रयोः तु जी नेत्रविषये मन्नेत्रम् इति न कस्यापि प्रमा भवति। नहि नेत्रेण यत् दृष्टर्दृष्टे विफललोपो विद्यते। अविनाशित्वात्। जी शक्तिधर्मो यदि अन्यदेवाथ यत् तत् किञ्चित् प्रकाशत्वाभिशब्दितं तन्मेय मात्र्यमानेषु नैव कुत्रापि संगतम् अतश्च प्रकटं विश्वं सर्वदैव भवेदिदम् अप्रकाशस्य भावस्य यदि च स्यात् प्रकाशनम्। विश्वं सर्वदैव अप्रकटितं स्यात्। ये तस्य भाषा सर्वमिदं विभाति अनुकृति अधिकरणे यत् प्रोक्तं तत्तु जी ये ज्योति जी इति विषये प्रोक्तं। जी स्वामी यच्चन्द्रमसि जी यच्चाग्नौ तत्तेजो विद्धि मामकम्। जी जी तमेव भान्तमनुभाति सर्वं तत्र ज्योति विषये प्रोक्तं। जी स्वयं ज्योतिष्ठम्। स्वयं ज्योतिष्वात्। तो अत्र यत् प्रोक्तं तो आत्मनः स्वप्रकाशात्मत्वात् परमेश्वरस्य परशिवस्य स्वप्रकाशात्मत्वे सति एव यदि अप्रकाशः स्यात् आत्मा स्वप्रकाश आत्मनः स्वप्रकाशात्मत्वं न स्यात् तो विश्वं सर्वम् अप्रकटं स्यात्। विश्वे यत्किमपि भासमानो मात्रमानमेयादिविधौ यत्किमपि भासते यत्किमपि प्रतीयते तत् परमेश्वरस्य सर्वव्यापकस्य परमेश्वरस्य स्वप्रकाशात्मत्वे सति एव एतेषां भानं भवति। अपि सुषुप्ति जी स्वप्नादीनां जी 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 स्वप्नेपि स्पष्टावभासनात् इत्यादि कारिकायां शिवदृष्टि इत्यस्मिन् शिव ईश्वर जी प्रतिविज्ञायाम् एवमेव प्रोक्तम्। जी तावदेवास्य हि एतस्वरूपं परिहानितः ज्ञानोत्पत्तिश्च भावस्य स्वरूपस्थस्य चेत् प्रथा। अस्य स्वरूप परिहानितः यदि अप्रकाशस्य भावस्य यदि स्यात् प्रकाशनं स्यात् तर्हि विश्वम् अप्रकटितं स्यात् विश्व जगदान्ध्यं स्यात्। वापि तस्य भाषा सर्वमिदं विभाति इत्यपि अत्र सुसङ्गतम्। किन्तु अत्र मन्ये परमेश्वरस्य स्वप्रकाशात्मत्वे सति एव परमेश्वरस्य यतो यत् यदस्माभिः अध्यासस्य तादात्म्य सादृश्यं न स्वीक्रियते। एभ्यः जी सादृश्यं स्वीक्रियते तादात्म्यमपि स्वीक्रियते जी जी संसर्गाध्यासेन इति वक्तुं शक्यते। अप्रकाशस्य भावस्य यदि स्यात् प्रकाशनं तावत् एव अस्य हि एतत् स्वरूपं परिहानितः ज्ञानोत्पत्तिश्च भावस्य स्वरूपस्थस्य चेत् प्रथा अविशिष्टे स्वरूपस्थ भावे विश्वस्य सानगिं तस्मात् प्रकाशो विश्वस्य परिच्छेदकनिष्ठितः। अर्थात परिच्छेदकः परिच्छेदकनिष्ठितः प्रकाशः यस्य यः परिच्छिन्नति तस्मिन् निष्ठितः तत् स्वातन्त्र्यावभासूत चित्राकार विभेदितः परिच्छेदक इत्थं चेत् परिच्छेद्यो भवेत् ततः। तो एवं परिच्छेदक परिच्छेद्य भावे यदि सातत्यं स्यात् तर्हि अनवस्था अत्र प्रसज्यते। मूलक्षतिकरी सेयम् अनवस्था पतिष्यति अतः सो अपरिच्छिन्नः परिच्छेदक उच्यते। यदि परिच्छिन्नः परिच्छेदकात् भिन्नः कल्प्येत चेत् तत्र येषां मते अनवस्था दोषः प्रसज्यते। तो अपरिच्छिन्नः एव परिच्छेदकः अर्थात स्वप्रकाश आत्मनः शिवस्य तत्तत् प्रमात्र प्रमाणादि विधौ यत् परिच्छिन्नत्वं भवति तच्च परिच्छिन्नत्वम् अपरिच्छिन्नः एव परिच्छिन्नतया प्रतीयते। अकाल्यस्तेन शास्त्रेषु तन्न कालस्य एतावता देशतः परिच्छेदः विमांसितम्। अकाल्यस्तेन शास्त्रेषु तन्न कालस्य गोचरः तेनास्य वेद्यधर्मत्वं कालस्य परिभाषितम्। यदि कालस्य मातारं परिच्छिन्द्यात् ततो ध्रुवं मातृलग्नैव कालस्य स्थितिर्निर्वाहमच्छति न च मात्रान्तरं किञ्चित् सम्भवेदनवस्थितेः तां हन्तुं वोपगम्यौसौ माता कालकलोज्झितः। स एव तु परिच्छेद्यो माता तल्लग्न एव चेत् सकालो मात्रमेयत्वे तर्हि एकस्य कथं तव। तो एतावता वादिना
अत्र शंका कृतं कालतः यदि कालश्च मातरं परिचिन्द्यात् ततः मातृलग्नेव कालस्य स्थितिः निर्वाहमच्छति किन्तु मात्रान्तरं किञ्चित् संभवेत् अनवस्थितेः तां हन्तुं वा उपगम्यौसौ माता कालकलोज्झितः य एव तु परिच्छेद्यो माता तल्लग्न एव च चेत् माता तल्लग्न सकालो मातृमेयत्वे तर्हि एकस्य कथं वद तो मातृनिष्ठितः कालः मेयनिष्ठितः कालः एकः कथं भवितुमर्हति भेदवादे हि भवतां निष्ठिता मतिरीदिशि। तो अत्र अस्य प्रत्युत्तरं दीयते अभिनवगुप्ताचार्येण यतो हि भवता ईदृशी मति भेदवादे निष्ठिता तर्हि एव मातृपरिच्छिन्नं कालं परिच्छिन्न कालेन भेदः प्रतीयते भवताम् अभेदवादिनां नस्तु नैव क्वाप्यस्ति खण्डना। कालादीनां कालादीनां यत् अस्माभिः मात्रान्तरं कश्चित् किमासीत् मात्र संबंधी कालः मेय संबंधी कालः एकः न भवति इति वादिना आशंकितं तत् प्रोक्तं नैव क्वाप्यस्ति खण्डना अर्थात एक एव कालः मातृअधिष्ठितं मेयधिष्ठितं च काल एक एव भवति भिन्नं भिन्नं न भवति। विश्वं मातृमयं येषां माता विश्वमयस्तथा तन्न काल कलाजाल जम्बालैः परमेश्वरः। यदि मातृमयं विश्वम और यत्र मेय माता विश्वमयं मातृमयं यत्र विश्वं भवति तत् काल कलाजाल जम्बालैः तत्परमेश्वरः न भवति। अर्थात परमेश्वरः कालाद्य अनवच्छिन्नः। चिति शक्ति प्रकाशो ही मालिन्यम अवलंबते अतस्ता तदा संवृतौसो पश्चात् प्रकट रूपतः। ये कालकला जाल जंबालेन किं भवति तेन चिति प्रकाश सुप्रकाशात्मा परमेश्वरः मालिन्यम अवलंबते किंचित मलिनवत् प्रतीयते और तेन स्वप्रभया एव तस्य मालिन्यम अपगच्छति। अतः स्वप्रकाशात्मतया स्वात्मानं प्रगडीकरोति स्वात्मानं विमृशति। ओम श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं बटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीराविष्टचतुष्कषष्टिनवकं वीरावली पंचकं श्रीमन्मालिनी मंत्रराजसहितं वन्दे गुरुमण्डलम्। ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने। तद्दिनं काचित् शंका आसीत् कृत्यानि त्रीणि वा पञ्च वा इति अनेन व्याख्यातं श्रीकण्ठाचार्येण। पंचकृत्यं यत् प्रोक्तं तत्र पंचमः कृत्यः तृतीयः कृत्यः भवति भूतसंप्लवः यत् प्रयन्नभिसंविशन्ति। जी जी आगमिकानां मते तत्र एकान्तता उच्छेदः न भवति ततः अपि भूयः भवति भूयस्यात् प्रतिमीलनम् इति आगमिकाः। कारणावस्थातः अपि पुनः सृष्टिर्भवति पुनः सृष्टिकृत्यं भवति पुनः संहारकृत्यं भवति। जी तो येषां चक्रम् अनवरतं भवति तेन परमेश्वरः तिरोदधाति जीवश्च बन्धदशां प्राप्नोति परमेश्वरः आच्छन्नः भवति। यदानीं परमेश्वरः अनुगृह्णाति अनुग्रहकृत्यं यदानीं करोति तदानीम् अस्मात् चक्रात् जीवं स्वरूप प्रकटनेन परमेश्वरः तेभ्यः जीवान् उद्धरति। यमैवैष विवृणुते तनुं स्वाम् तेनीश लभ्यता तनुते यमैवैष वृणुते तनुं स्वाम् यमैवेश वृणुते तनुं स्वाम्। परमेश्वरः यम अनुजिघृक्षते तस्य अनुग्रह। अतएव यास्क पठितेभ्यः
जन्म वेदेपि यत् लिखितं यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रियन्त विसंविशन्ति अत्रापि यद्यपि कृत्यानि त्रीणि एव कृत्यानि तथोपि अस्य पूर्वमेव प्रतिज्ञातं यत् सगुण ब्रह्म प्रतिपादन परस्य सूत्राणां ब्रह्मसूत्राणां अनुरूपम् अनेन व्याख्यातं श्रीकण्ठ भाष्यकारेण चिदम्बरम् उच्यते। अच्छा कृष्णन महाभागा अस्माभिः तद्दिनं किं पठितमासीत् तत्र स्वामिचरणः तत्र यथा पञ्चकृत्यम् इति उक्तं जी आगमिकानां कृत्यत्रयं न तत्र वैदिकानां कृत्यत्रयम् आगमिकानां कृत्यपञ्चकम् नाम एवमेव वैदिकानाम् अवस्थात्रयम् आगमिकानाम् अवस्थापञ्चकम् इति एवं तत्र चतुर्थी अवस्था तत्र तत्र समाधि सम्प्रज्ञातसमाधिरूपेण पञ्चमी अवस्था असम्प्रज्ञातसमाधिरूपेण परिगणितुं शक्यते वा इति समाधेः अत्र मन्ये नास्ति सङ्गतिः समाधिदशायाः पातञ्जलानां समाधिः अत्र येषां सङ्गतिः न भवति समाधिदशायाः तत्र पञ्चमी यथा चतुर्थी दशा भवति तुरीयदशा जी तुरीयदशा भवति जाग्रदादीन् अपेक्ष्य भवति तुरीय ಕಟ್ಟ ಇಡ್ತೆ ಕನೆಕ್ಷನ್ ಕಟ್ ಆಯ್ತು இது ஆறுது அடிக்கடி ஆறுது சொல்லிட்டு வச்சு இப்போ ஒரு 2 வாரமா சொல்லலாம் என்னால சரியா 2 வாரமா ஃப்ளக்சுவேஷன் இது இதாயிடுச்சு வந்துடும் இப்போ கொஞ்சம் ஒரு 2 நிமிஷத்துல வந்துடும் திருப்பி இந்த புக் ஒரிஜினல் புக் உங்கள்கிட்ட இருக்காது இல்ல சார் இல்லையா இந்த நானும் கேட்டேன் ஆனா நல்லா இருக்கு இவருக்கு எங்கேருந்து இவ்வளவு நல்லா இருக்குன்னே தெரிய மாட்டேங்குது அவ்வளோ ரிஃப்யூஸ் கொடுக்குறாரு ரொம்ப இது ரொம்ப ஆச்சரியமா இருக்கு நாப்புட்டோ வாய்ஸ் எப்படி கரெக்ட்டா வந்துச்சு दिवाकर जी வந்துட்டார் दिवाकर जी नमस्कार हाँ हाँ ये अत्र मम ध्वनि इदानीम् आयाति किञ्चित् इंटरनेट इत्यस्मिन् व्यवधानं जातम् अत्र उच्यते मया अनुमतिः प्राप्यते पुनः कदाचित् श्रोष्यामि श्रोवणं तो अत्र समाधि इत्यपि सम्प्रज्ञात असम्प्रज्ञात समाधि इत्यस्यापि कृत्य द्वितीयेषु संयोगः द्वितीयेभ्यः संयोगः शक्यते केषाञ्चित् मते जी जी अत्र तु अस्माभिः मातृचक्र विवेके पठितम् अधीतं जी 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 तो ये किं भवति श इति वर्णेभ्यः लक्षिता तुरीयावस्था भवति जागृदादीन् अपेक्ष्य ये माया संख्या तुरीयं तेषां जागृत स्वप्न सुषुप्ति इत्यादीनाम्
अन्वयव्यतिरेकरीत्या अवशिष्टा भवति तुरीया। और येषां नैरपेक्षेण जागृदादि नैरपेक्षेण भवति तुर्यातीत अवस्था। आत्मनि विश्रान्तः इदानीं विश्रान्ति अवस्थायां तत् भवति तुर्यातीत अवस्था। तत्र तुरीयम् अपि न भवति और जागृदादीनाम् अवस्थानां तत्र व्यापारः नास्ति। तो आगमिकानां मातृकाचक्र विवेक दिशा तुरीयावस्था भवति जागृत स्वप्न सुषुप्ति इत्यादि अपेक्षया तुरीया। और तुर्यातीतः भवति स्वसंविदाकारतया अवस्थितिः। तो श इति वर्णेभ्यः तुरीयावस्था निर्दिश्यते। हलक्षमण्डली इत्यनेन तुर्यातीत अवस्था निर्दिश्यते। तत्र हकारे और क्षकारे उभयोः परमेश्वरवाचकत्वात् क्षकारः तत्र स्वसंविदाकारतया सर्वावस्था अतीतः चतुर्भिः अतीतः तुर्यातीतः नामतः अपि तुर्यातीतः नाम तुर्या चतुर्भ्यः अतीतः तद्भवति तुर्याति शुद्ध आगमिकरीत्या। और अन्यत्र तु प्रसिद्धम् एव। किन्तु अत्र ये कदाचित् प्रसङ्गः स्यात् ये एवं शिवस्य पंचकृत्यकारित्वोपपादक सर्वज्ञत्वादिरूप षडंग प्रसिद्ध्या जन्मादिकारणत्व तदुपादक प्रवृत्ति निमित्तक भुवनादीनाम् अष्टकाभिधेयत्व प्रसिद्ध्या च तद विषयाणामेव कारणवाक्यानां यथाश्रुतार्थपरत्वस्य न्याय्यत्वावधारणात् जन्मादिकारणत्वोपपादक गुणजातस्य तत् कृप्ततया तदाक्षेप अनापेक्षणेनैव बुद्धिलाघवात् जन्मादिकारणत्वात् प्रवृत्तिनिमित्तकनाम अष्टकसंवादात् चेत् इत्याशयेन सर्वज्ञत्वादि विशिष्टम् अष्टाविधानाधिकरणम् इति चेत् इति विशेषण द्वयम् उपन्यस्तम्। तो ये पंचकृत्यकारित्वं यद्भवति यथा द्वितीय सूत्रस्य अस्य सूत्रस्य व्याख्याने भवति विशिष्टस्य जगतः विशिष्टस्य ब्रह्मणः कर्तृत्वं भवति ईश्वरस्य कर्तृत्वं। तत्र इहापि अष्टगुणविशिष्टस्य परमेश्वरस्य पंचकृत्य विधातृत्वं भवति। तो तत्र प्रमाणम् अनेन प्रसिद्धिरेव कृतं शास्त्रान्तरेषु प्रसिद्धम् इति लिखितम्। केषाञ्चित् तत्र शङ्का भवति यत् परमेश्वरः पंचकृत्यः परमेश्वरस्य त्रीणि एव कृत्यानि इत्यादि वा। तत्र ये अतीव निपुणं प्रतिपादितम् अप्पय्य दीक्षितमहाभागेन। अच्छा, तो कदाचित् मध्ये अंतराले उपस्थीयते भवता। प्रणम्यन्ते। नारायण नारायण। हाँ जी, शिवार्कमणि दीपिका ग्रन्थः वर्तते। यस्म वयं को आसम् यः खलु अन्यो अन्तरात्मा आनन्दमयः इति प्रस्तुत्य सैषानन्दस्य मीमांसा भवति इत्यारभ्य अभ्यासात् निरतिशयानन्द शिरस्कत्वेन स एको ब्रह्मण आनन्द इति निरूपितः। आनन्दात् अत्र आनन्दादीनां ब्रह्मत्वे विकल्पो वा समुच्चयो वा चेत् पठितमासीत्। नामाष्टकेषु अन्योन्तरात्मा एकवारम् अस्य बहुधा मूलं श्रीकण्ठभाष्यं पठ्यते। अत्र आनन्दादीनां ब्रह्मत्वे विकल्पो वा समुच्चयो वा। विकल्पे धर्माणां अत्र समुच्चयपक्षे अत्र जगतो अत्र आनन्दादीनां ब्रह्मत्वे विकल्पो वा समुच्चयो वा
विकल्पे श्रुतहान्यादिदोषप्रसङ्गो व्यवस्थितविकल्पेऽपि ब्रह्मानेकत्वप्रसङ्गः समुच्चयपक्षे तेषां धर्मरूपत्वात् निखिलजगन्निर्माणोपाय ज्ञानविशेषविशिष्टब्रह्मत्वात् सम्भवः अपि च मायान्तु प्रकृतिं विद्यादिश्रुतिर्हि मायाया अचेतनाय जगत्कारणस्वामिधत्ते तदेव युक्तम् ब्रह्मणो ज्ञानरूपस्य जगत्कारणत्वे तस्य विकारापत्या निष्कलं निष्क्रियं शान्तम् इत्यादि श्रुतिभङ्गप्रसङ्गः अथ सर्वथापि ब्रह्मणो जगत्कारणत्वादि लक्षणम् अभिधातुम् अशक्यम् इत्येवम् आदौ पूर्वपक्ष विक्षेपे प्राप्ते ब्रूमः यद्यपि जन्मादेर पूर्व पक्ष आक्षेपे प्राप्त एव विक्षेपे इति विक्षेप एव आक्षेप एव विक्षेपः यद्यपि जन्मादेर जगन्निष्ठत्वेन ब्रह्मण्य सम्बन्धः तथापि ताटस्येन लक्षणत्वं युज्यते यत् सर्वज्ञत्वादिविशिष्टमष्टाविधानाधिकरणं शिवत्वं तदेव जगत्कारणं ब्रह्मेत्युच्यते आनन्दादीनाम् अत्रैव धर्माणां पर्यवसानं भवति सर्वज्ञत्वं नित्यतृप्तत्वम् अनादिबोधत्व स्वतन्त्रम् अलुप्तशक्तिमत्वम् अनन्तशक्तिमत्वं चेत् एतानि सर्वज्ञत्वादीनि नित्य अपरोक्षान् अपेक्षित बाह्यकरण निष्कलङ्कानुभव विषय निखिल वस्तुत्वमिह सर्वज्ञत्वम् यस् सर्वज्ञः सर्वविद्यस्य ज्ञानमयं तप इत्यादि विरिदं ब्रह्मणः सिद्धम् अनेन सकलचेतन बहुविध कर्म फल भोगानुकूल तत्तत् शरीर निर्माणोपाय सामग्री विशेषज्ञं ब्रह्म निमित्तं भवति निरस्त समस्त एतावता ब्रह्मनिमित्तं भवति निरस्त समस्त उपप्लवकलङ्क निर्दर्शयानन्द परिपूर्णत्वम् इह नित्यतृप्ति इदानीं नित्यतृप्त्वादीनां नित्यतृप्ति एकैकं कृत्वा परिभाषते सर्वज्ञत्वं नित्यतृप्तत्वम् अनादिबोधत्वं स्वतन्त्रम् अलुप्तदृक्शक्तिमत्वं पञ्चशक्तयः सन्ति परमेश्वरस्य च इत्येतानि सर्वज्ञत्वादीनि अच्छा सर्वज्ञत्वं अत एवं यद् सर्वज्ञत्वादि विशिष्टम् इत्यादिना संक्षिप्तमर्थं जातम् अर्थजातं प्रपञ्चेन उपपादयति सर्वज्ञत्वम् इत्यादिना अत आनन्दादीनां विकल्पादिचिन्ता निरार्थिकी विकल्पे येषाम् आनन्दादीनां यदि विकल्पपक्षेऽपि येषां सिद्धिर्न भवति विकल्पपक्षे किं कः दोषः विकल्पपक्षे किं भवति विशिष्टब्रह्मत्वासम्भवः विकल्प समुच्चयपक्षे विकल्पपक्षे ब्रह्मानेकत्वप्रसङ्गः आनन्दादीनां ब्रह्मानेक यदि आनन्दमयावच्छिन्नः स भिन्नः प्राणमये अवच्छिन्नः स भिन्नः मनोमये अवच्छिन्नः स भिन्नः एवं ब्रह्म नानात्वप्रसङ्गः आयाति ब्रह्मानेकत्वप्रसङ्गः विकल्पे समुच्चये किं भवति समुच्चये विशिष्टब्रह्मत्वासम्भवः धर्मरूपत्वात् निखिलजगन्निर्माणोपाय ज्ञान विशिष्ट ब्रह्मत्वासम्भवः यदि समुच्चयः यदि एक एव ब्रह्मान्नमयादिषु भवति तर्हि सृष्ट्यादि उत्पादनाय यद् ज्ञानं भवति तद् विशेषणविशिष्ट ब्रह्मणि तद् विशिष्ट ब्रह्मत्वासम्भवः तादृशस्य ब्रह्मणि तादृशी असम्भवः दोषः समायाति अतः एव उभयत्र वैयर्थ्यम् उभयत्र वैयर्थम् एवं चात्र तत्त्वप्रयोगे क्वासम्
अत आनन्दादीनां विकल्पचिन्ता निरर्थिका इति अन्तेन ग्रन्थसन्दर्भेण आनन्दादीनां विकल्पचिन्ता समुच्चयचिन्ता भङ्ग्या समुच्चयचिन्ता अपि निरर्थकम् निरर्थिका इत्यन्तेन ग्रन्थसन्दर्भेण तत्र सर्वज्ञत्वादि षट्कं प्राणिनिकायस्य तत्तद् अनुष्ठितकर्मज्ञानानुसारेण वैषम्य नैर्गृह्ण्ये विना अनादिकालप्रवृत्तपञ्चकृत्यकर्तृतायाम् उपयुज्यते सर्वज्ञत्वादि षट्कं कथम् उत्पद्यते सर्वज्ञत्वादि तो विशिष्टस्य सृष्टिकर्मणि उपयोगी विशिष्टज्ञानोपेतत्वं ब्रह्मणः प्रयुज्य तत् सम्भवति सृष्टिकर्मणि तो तत्र सर्वज्ञत्वं स्थितिकर्मणि नित्यतृप्तत्वं तृप्तां तर्पयति किं वर्तते आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं स्वतः तृप्ता अन्यां तर्पयति नित्यतृप्तत्वम् अनादिबोधित्वं यत् प्रलयादिसाक्षित्वं प्रलयसुषुप्तिसाक्षित्वात् अनादिबोधित्वम् एवं पंचकृत्येषु प्राणिनिकायेषु वैषम्य नैर्घृण्य इत्यादि विना अनादिकाल प्रवृत्त पंचकृत्य कर्तता ये अनादिकाल प्रवृत्तम अत्र विशेषणं वर्तते अनादिकाल प्रवृत्तं किम् अनादिकाल प्रवृत्त अनादिकाल प्रवृत्तम् एक तस्य मङ्गलाचरणं भवति प्रतिविज्ञाहृदये ओम नमः शिवाय सततं पंचकृत्य विधायिने सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासिने प्रतिविज्ञाहृदयस्य मङ्गलाचरणं क्षेमराजेण कृतं तो तत्र ओम नमः शिवाय सततं पंचकृत्य विधायिने नाम पंचकृत्यानां सातत्यं भवति तत्र एक क्वचित् विरामः न भवति अनवरतं पंचकृत्यानाम् अपि तत्र केचन सततं पंचकृत्य सततम् इति पदस्य पंचकृत्येन अन्वयम् इच्छन्ति ओम नमः शिवाय सततं पंचकृत्य विधायिने बिना अनादिकाल प्रवृत्त पंचकृत्य कर्तृतायाम् उपयुज्यते यह खलु सृज्य पालनीय संहार्य तिरोभावनीयादि अनुग्राह्य जातम अशेष विशेष संगीतम अनादिसिद्धेन बोधेन सदा प्रत्यक्षम् अनुभवति तदनुकूलादि असंख्येय शक्तिशाली च भवति सर्वं च प्रपंचम् अधितिष्ठति स्वयं निरतिशयानंद नित्यतृप्ततया प्रपंचानपेक्षेणैव स्वयं एतावता तटस्थलक्षणा आसीत् इदानीं स्वरूपलक्षणया स्वयं च निरतिशयानंद नित्यतृप्ततया स्वतः सिद्ध तत्त्वावबोधोपहत भक्ता विषयरागद्वेषोन्मेषतया च स्वार्थ परार्थ प्रयुक्त सृष्ट्यादि वैषम्य नैर्घण्य रहितश्च भवति स एव अस्य प्रपंचस्य उक्तविधया पंचकृत्यानि कर्तुं शक्नोति अन्यस्य तत्र पंचकृत्यकारित्वं नास्ति अत्र प्रत्यभिज्ञादार्शनिकाः अपास्ता ते तु कथयन्ति तथापि तद्वद् पंचकृत्यानि करोति माया प्रमाता तथापि संसरणदशायां संसारी दशायाम् अपि तथापि तद्वत् पंचकृत्यानि करोति परमेश्वरवत् पंचकृत्यानि करोति तत्र हेतुः किं भवति बीजावस्थापनतस्तानि अग्रिमं सूत्रं वर्तते प्रतिविज्ञाया तो ये तत् लक्षणानि न सन्ति पंचकृत्यानां लक्षणानि अभिधानानि न सन्ति पंचकृत्यकारित्व हेतूनि सन्ति विलापनतस्तानि तः विलापनतः अत्र तसिल् प्रत्ययेन हेतुः प्रतीयते हेतुभावः नान्यस्य इति एतेषां मते शिवार्कमणिदीपिकाकार मते अन्यः कश्चित् माया प्रमाता इत्यादीनाम् अत्र प्रसङ्गः नास्ति प्रपञ्चस्य
स एवस्य प्रपञ्चस्य उक्तविधया पञ्चकृत्यानि कर्तुं शक्नोति। स एव इति अवधारणेन अन्ये सर्वेपि निरस्ता। ये प्रत्यभिज्ञा हृदय उक्ता माया प्रमातारः येषाम् अत्र निरसनं जातम्। अल्पशक्तिकत्वम् अनन्तशक्तिकत्वं च उपादानभावे अपि उपयुज्यते। अलुप्तशक्तिकत्वम् अनन्तशक्तिकत्वं च प्रपंच उपादानभावे अपि उपयुज्यते। प्रपंचस्य यदि उपादानकारणम् ईश्वरः इति मन्येत तर्हि अपि ईश्वरस्य अलुप्तशक्तिमत्ता और अनन्तशक्तिकत्वं यथावत् प्राप्यते। भाष्ये सर्वज्ञतादिषु कस्यचित् क्वचित् उपयोगवर्णनं यथार्हम् अन्यत्र अपि उपयोगस्य उपलक्षणम्। अलुप्तशक्ति अनन्तशक्तिकत्वं प्रपंचस्य उपादानभावेपि यथावत् तिष्ठति, किन्तु सर्वज्ञतादि कस्यचित् क्वचिद् उपयोगवर्णनं यथार्हम् अन्यत्रापि उपयोगस्य उपलक्षणम्। तो सर्वेपि सर्वज्ञाः ये तत्र निर्दिशय सर्वज्ञबीजं सर्वे अनेन स्फुटतामेति सर्वज्ञत्वमिति स्फुटं योगादिभिः अधिष्ठेन सर्वज्ञत्वं परमेश्वर सदृशं सर्वज्ञत्वं यस्य कस्यापि अन्येषामपि भवितुं शक्नोति। तत्र एवं नामाष्टके शिवशब्दे च यथासंभवं जन्मादिकारणत्वत् तदुत्पादक प्रवृत्तिनिमित्तके भाष्यकृतं कस्यचित् कयाचिद् व्युत्पत्त्या प्रवृत्तिनिमित्त प्रदर्शनं व्युत्पत्त्यन्तरेण संभवतां प्रवृत्तिनिमित्तान्तः अन्तराणाम् अपि उपलक्षणम्। प्रवृत्तिनिमित्त व्यतिरिक्तानामपि तत्र उपलक्षणं भवति नामाष्टके शिवशब्दे। यथासंभवं जन्मादिकारणत्वं तु भवति एव, तत्र कस्यचित् कयाचित् एव व्युत्पत्त्या प्रवृत्तिनिमित्तप्रदर्शनं व्युत्पत्त्यन्तरेण संभवतां तत्र व्याख्यानपूर्वकम् अपेक्षितार्थान् आविष्कुर्मः। तो ये व्युत्पत्त्यन्तरेण संभवतां या अपरा व्युत्पत्तिः सा व्युत्पत्तिः का इति अग्रे वक्ष्यते। अत्र व्याख्यानपूर्वकम् उपेक्षिता अर्थान् आविष्कुर्मः। व्याख्येय अंशव्याख्यानपूर्वकं यदंशः व्याख्येयं तस्य व्याख्यानपूर्वकं यो अर्थः सुसंगतं तम् आविष्करोमि तन्नाविष्कुर्मः। न तु व्युत्पन्न अन्तरेण किं सम्भवति तदर्थम् तमर्थम् आविष्कुर्मः। ननु आनंदो ब्रह्मेति श्रुतिः आनंदस्य वैषयिकसुखन्यायप्राप्त सुखमिश्रणराहित्यरूपं निरस्त समस्त उपप्लवकलङ्कत्व निरतिशयत्वं च न प्रतिपादयति। आनंदो ब्रह्मेति व्यजानात्। तो अस्मिन् सुखन्यायप्राप्त न्यायप्राप्त दुःखमिश्रणराहित्यरूपं निरस्त समस्त उपप्लवकलङ्कत्वं निरतिशयत्वं च न प्रतिपादयति। ये वादिना एतावता यद् पंचकृत्य तद् कर्तृत्वं यद् भाष्यकारे कस्यचित् कयाचित् ये अत्र सर्वज्ञत्वे और अनन्तत्वे नित्यम् अलुप्तशक्तिकत्वम् और अनन्तशक्तिकत्वम् इति यावत्तु बाधा नास्ति। अवशिष्टेषु नाम अनादिबोधित्वं नित्यतृप्तिः सर्वज्ञत्वम् अत्र बाधा आयाति। तत्र कस्यचित् कयाचित् व्युत्पत्त्या प्रवृत्तिनिमित्त प्रदर्शनं तत्र प्रवृत्तिनिमित्तिः निमित्तं भवति। ननु अत्र शंका उदयति आनंदो ब्रह्म इति व्यजानात्। अत्र श्रुतिः आनन्दस्य वैषयिकसुखन्यायप्राप्त दुःखमिश्रणराहित्यरूपं। ये दुःखमिश्रणम् अत्र किं किञ्चित् कत्वं कदाचित् कत्वं किञ्चित् कत्वं कदाचित् कत्वं सातिशयत्वं सातिशयत्वं किञ्चित् कत्वं कदाचित् कत्वम् एतेषामेव दुःखरूपत्वं। तो आनंदो ब्रह्म इति श्रुतिः दुःखमिश्रणराहित्यरूपं निरस्तसमस्त उपप्लवकलङ्करूपं निरतिशयत्वं च न प्रतिपादयति।
नापि आनन्दवत्वं ब्रह्मणः प्रतिपादयति, न तु उपप्लवकलङ्कत्वराहित्यं प्रतिपादयति, राहित्यरूपं दुःखं मिश्रणराहित्यरूपं न प्रतिपादयति, और न च आनन्दवत्वं ब्रह्मणः प्रतिपादयति। किन्तु तस्य आनन्दरूपत्वम् एव इत्याशङ्क्य पूर्वसन्दर्भानुसारेण उदाहृतश्रुतेः तदाभूत आनन्दवद् ब्रह्म इत्यर्थे पर्यवसानं दर्शयति। तो न तो ब्रह्मणः आनन्दवत्वं प्रतिपाद्यते अनया श्रुत्या, न तो समस्त दुःखमिश्रणराहित्यरूपं प्रतिपाद्यते, किन्तु तस्य आनन्दरूपत्वम् एव इति आशङ्क्य। आनन्दरूपत्वमेव, आनन्दो ब्रह्मेति व्यजानात्, यद्वा अपरः व्यानन्दं किम् आनन्दो ब्रह्मेति न व्यजानात् किमर्थं यो वेद निहितं गुहायां यो वेद निहितं गुहायां परमे व्योमन् यस्तन्न वेद न विभेति कुतश्चन इति। आनन्दं ब्रह्मणो विद्वान्, आनन्दं ब्रह्मणो विद्वान् न विभेति कुतश्चन, न विभेति कुतश्चन इति तत्र द्वितीयान्तं वर्तते। आनन्दं ब्रह्मणो विद्वान्, किन्तु अत्र आनन्दो ब्रह्मेति व्यजानात्। आनन्दो ब्रह्मेति व्यजानात् इति अत्र तत्र एकान्ततः दुःखं मिश्रणराहित्यमपि नास्ति, आनन्दस्य निर्तिशयत्वमपि तत्र नास्ति। तो किं वर्तते, आनन्दरूपत्वमेव वर्तते, ब्रह्मणा आनन्दरूपत्वमेव इत्याशङ्क्य पूर्वसन्दर्भानुसारेण उदाहृतश्रुतेः तथा भूत आनन्दवद् ब्रह्म इत्यर्थे पर्यवसानं दर्शयति। यः खलु इत्यादिना। यः खलु एको वर्तते, यः खलु आनन्दो ब्रह्मेति व्यजानात् आनन्दाध्येव खल्विमानि भूतानि जायन्ते। यः खलु इत्यादिना। न यः खलु इति भाष्ये यः खलु अत्र वर्तते। यः खलु अन्यो अन्तर आत्मा आनन्दमय इति प्रस्तुत्य सैषानन्दस्य मीमागुंसा भवति इत्यारभ्य अभ्यासात् निर्दिशयानन्दशिरस्कत्वेन स एको ब्रह्मणो आनन्द इति निरूपितः। अन्योन्तर आत्मानन्दमयः अभ्यासात् निर्दिशय आनन्दशिरस्कत्वेन। अभ्यासः किम्? अभ्यासात् ये सैषानन्दस्य मीमांसा भवति इत्याद आरभ्य ये एक मानुष आनन्दमस्य पूर्वं किं वर्तते? युवा स्यात् साधु, युवा आशिष्टो दृढिष्ठः बलिष्ठः अध्यायकः। अध्यायकः युवा स्यात् साधु युवाध्यायकः। युवा स्यात् साधु युवाध्यायकः। तस्य इमा वित्तेन पूर्णा स्यात्। तस्य सर्वं तस्य नानन्दः स्यात्। श्रोत्रियस्य चाकामः तस्य। एतावता प्रथमे अंशे अभ्यासात्, द्वितीये अंशे निर्दिशय आनन्द। श्रोत्रियस्य अकामः तस्य निर्दिशय आनन्द, स एको ब्रह्मण आनन्द इति निरूपितः। परब्रह्मधर्मत्वेन ये यः खलु इति तस्य प्रियमेव शिरा, अन्यो अन्तर आत्मा आनन्दमयः। अत्र मयट् इति प्रत्ययेन आनन्दमयोऽभ्यासात् इत्यत् अस्मिन् सूत्रे अस्य बहु निरूपणं भवति। तत्र आनन्दमयस्य अमुख्यत्वं स्वीकृतं, किन्तु अत्र आनन्दमयस्य एव अस्य यथा अस्य श्रुतेः अर्थः एवं प्रदत्तं किन्तु तस्य आनन्दरूपत्वमेव, तस्य ब्रह्मणः आनन्दरूपत्वमेव इत्याशङ्क्य पूर्वसन्दर्भानुसारेण उदाहृतश्रुतेः तथा भूत आनन्दवद् ब्रह्म इति अर्थे पर्यवसानं आनन्दवत्। अत्र न तो आनन्दः किन्तु आनन्दसदृशः, आनन्दवत्। और अत्र अस्माकं मते तु
यस्मिन् मयट् प्रत्ययः प्राचुर्यार्थे भवति विकारार्थे नहि अतएव आनन्दमयस्य अमुख्यत्वम्। यः खलु इत्यादिना प्रस्तुत्य इति अतो अन्यो अंतर आत्मा आनन्दमयः। अतो अंतर आत्मानन्दमयः विज्ञानमयम् अपेक्ष्य विज्ञानमयम् अपेक्ष्य अंतर आत्मा आनन्दमयः। तेन सैन्धवखिल्ये लवर्णरस विरोधिनो रसान्तरस्य एव आनन्दमये एव आनन्दमये प्रियमोदादिरूप सर्वा अवयवयुक्ते सुखविरोधिनो दुःखस्यानुप्रवेशो नास्ति इत्याद्य विशेषणार्थ सद्भावः सूचितः। यद् पुरा दुःखादि सम्मिश्रणम् आसीत्, दुःखं हि नाम सातिशयत्व किंचित् कत्व कादाचित् कत्वं निरतिशय शिरस्कत्वेन अभ्यासादित्यनेन द्वितीय विशेषणार्थो दर्शितः। यदानीं शिवार्गमणिः अधीयते तदानीं भाष्यं मनसि स्थापनीयम्। यदानीं भाष्यम् अधीयते तदानीं सूत्रं किं भवति? जन्माद्यस्य यतः। चौकम्बा प्रकाशने वर्तते मूल किं ये शिवार्गमणिः शिवार्गमणिदीपिका वर्तते। तद् अन्विष्यताम्। मया कृतम्। अस्य अवशिष्टाः भागाः क्व प्राप्स्यामः? वर्तते त्रिपुरा रहस्य ज्ञानखण्डस्य मन्यत्र सावशेषः वर्तते, अस्य अग्रे अपि बहु वर्तते, तत् तस्मिन् न प्रकाशितम्। ये सम्पूर्णम् अन्विष्यतां, यदि नेट् मध्ये मिलति तत् अत्र अपलोड् क्रियतां, PDF फैल् अपलोड्, द्वितीयः खण्डः अपलोड् क्रियते। तेन सैन्धवखिल्ये लवणरसविरोधिनो रसान्तरस्यैवानन्दमये प्रियमोदादिरूप सर्वा अवयवयुक्ते सुखविरोधिनो दुःखस्यानुप्रवेशो नास्ति इत्यादि विशेषणार्थ सद्भावः सूचितः। निर्तिशय अखण्डैकरसत्वं यद्भवति यथा भवति निर्तिशय शिरस्कत्वेन अभ्यासाद् इत्यनेन द्वितीय विशेषणार्थो दर्शितः। ब्रह्मण आनन्द इति श्रुतिभागोदाहरणेन आनन्दस्य ब्रह्मधर्मत्वं दर्शितं, न तु ब्रह्मत्वम्। ननु ब्रह्म धर्मस्तथा भूतानन्दः कथम् इह वाक्ये ब्रह्मेति व्यवदिश्यत इत्याशङ्क्य तद्गुणसारत्वात्। तो अत्र ब्रह्मधर्मत्वं, ब्रह्मधर्मः तथा भूतमानन्दः कथम् इति इह वाक्ये, अस्मिन् वाक्ये आनन्दो ब्रह्मेति व्यजानात् इत्यस्मिन् आनन्दः ब्रह्मणः धर्मः कथं कुतस्मात् परिकल्प्यते भवता इत्याशङ्क्य तद्गुणसारत्वात्। तत्र पुरा सैन्धवखिल्ये लवणरस इत्यादीना तद्वत् तत्र सारत्वात्, गुणसारत्वात् वक्ष्यमाणन्यायेन अभेदोपचारादित्याः प्रचुरत्वात् ब्रह्मत्वेन उपचर्यत इति। अत्र मयट् प्रत्ययः प्राचुर्यार्थे वर्तते। तो प्रचुरत्वात् ब्रह्मत्वेन उपचर्यते। सर्वज्ञत्वनिरुक्ता अनपेक्षित बाह्यकरणे बाह्यकरणेति करणे बाह्यत्वविशेषणेन सूचितं ब्रह्मणो मनः सद्भावं यानन्दानुभवोपयोगिता निरूपयति मनसैवेति। ये मनसैवेति क्व वर्तते? मनसा मनसैव महानन्दानुभवो ब्रह्मणो मनसैव महानन्दानुभवो न बाह्यकरणद्वारा। तादृश आनन्दभोगरसिकं ब्रह्म नित्यतृप्तम् इत्युच्यते। ब्रह्मणो मनसा एव महानन्दानुभवो न बाह्यकरणद्वारा। ये मनसा इति न बाह्य इति सृगचन्दनादि विषय सुखानुभववत् बाह्यकरणं परम्परयापि नापेक्षत इत्यर्थः। आनन्दस्य सृगचन्दनवनितादि
रूपेण व आनन्दस्य अभिव्यक्तिर्भवति। तो एषु विषयसुखानुभववत् बाह्यकरणं परम्परयापि नापेक्षत। मनसैव महानन्दानुभवो न बाह्यकरणद्वारा। अत्र मनसा इति केवलं तत्र अवताराय शिष्यबुद्ध्यादौ अवताराय, नो चेत् शिष्याः कदानीमपि नैव ज्ञास्यन्ति। ब्रह्मणि तु मनसः भावः नास्ति। अप्राणो यमनो शुभ्रः इत्यादि श्रुतिषु ब्रह्मणः मनसैव महानन्दानुभवः भवति इति बाह्यकरणादीनां व्यावर्तनाय। आत्मरतिः, आत्मक्रीडः, आत्ममिथुनः इत्यादिवत् ब्रह्मणः मनसैव भवति। मनसैव नाम मन नाम कश्चित् इन्द्रियः, तद्द्वारेण संकल्पविकल्पात्मकः आनन्दः ब्रह्मणः भवति तन्न। ननु आकाशशब्दः प्रसिद्धिप्राचुर्यात् भूताकाश परस्यात् इत्याशङ्क्याः। आकाशः यद्येष किं वर्तते, यद्येष आकाश आनन्दः, आकाश आनन्दो न स्यात् कः प्राण्यात्। ननु आकाशशब्दः प्रसिद्धिप्राचुर्यात् भूताकाशपरस्यात् इत्याशङ्क्याः विशेषाभावात्। विशेषाभावात् सर्वप्रपञ्चशरीरकस्य भूताकाशशरीर प्रतिपादनमात्रेण न कश्चिद् अतिशयो वर्णितो भवति इत्यर्थः। प्रसिद्धभूताकाशरूपाम्बरव्यतिरेकेण किमिदं चिदम्बरं नाम इत्याकाङ्क्षायां निखिल इति। अस्य अग्रे किञ्चित् भाष्यमपि अध्येय। सत्यात्म प्राणारामं मन आनन्दं शान्ति समृद्धम् अमृतम् इति। आकाशत अत्र शिवार्कमणिदीपे अनेन श्रीकण्ठाचार्येण बह्व्यः श्रुतयः उदाहृताः, किन्तु कुतस्मात् उदाहृता इति न स्पष्टीकृतम्। तथा हि श्रुतिः आकाशशरीरं ब्रह्म सत्यात्म प्राणारामं मन आनन्दं शान्ति समृद्धिम् अमृतम्। तैत्तिरीय उपनिषद वर्तते। उपनिषद शांति, अच्छा, शांति समृद्धम अमृतम आकाश शांति समृद्धम अमृतम इति प्राचीन योग्योपास्व वर्तते। आकाशत इत्याकाशः प्रकाशश्चिदम्बरम् उच्यते। अत्र आकाश इति पदेन भौतिकः स्थूलः आकाशः इति व्यावर्तनाय प्रकाशश्चिदम्बरम् उच्यते। आकाश इति पदेन प्रसिद्धभूताकाशः, आकाशो अवकाशः, अवकाशः, आकाशो हि नाम अवकाशः। प्रसक्तार्थं विहाय अप्रसक्तार्थः कथं कल्प्यते? प्रकाशश्चिदम्बरम् उच्यते। तो प्रसिद्धभूताकाशरूप अम्बरव्यतिरेकेण किमिदं चिदम्बरं नाम इत्याकाङ्क्षायामाह निखिल न भूताकाशः विशेषाभावात्। तो अग्रे यत्पक चिदम्बरम् इत्युच्यते। अतः चिदम्बरम् इति उक्ते सति एव स्थूलाकाशः भूताकाशः इति वा निरस्यते। निखिल जगदण्ड षण्ड बुद्बुद निकुरुम्ब जलधिस्थानीय परप्रकृति रूपा परमशक्तिर्हि चिदम्बरम् उच्यते। चिदाकाशः किम्? एकः श्लोकः वर्तते। ब्रह्माण्ड बुद्बुद कदम्बक संकुलोऽयं मायोदधिर्विविध दुःख तरंगमाल्यम्। ब्रह्माण्ड बुद्बुद कदम्बक संकुलोऽयं मायोदधिर्विविध दुःख तरंगमाल्यम्। आश्चर्यमम्ब झटिति प्रलयं प्रयाति त्वध्यान संतति महाबड़वा मुखागलम्। निखिल जगदण्ड षण्ड, जगद नाम ब्रह्मांड निकरः, ब्रह्मांड खंड बुद्बुद निकुरम्ब, बुद्बुद निकुरम्बाः समूहाः सन्ति यस्मिन् समुद्रे जलधि कारणार्णवे यद्वा कारणार्णवे तज्जलधि स्थानीया परम प्रकृति रूपा। तो सा मम योनिरप्सन्तः समुद्रे इति प्रोक्तं वेदे। तो एनमेव भावमुद्दिश्य
जलधिस्थानीया परमवृत्तिरूपा परमशक्तिर्हि चिदम्बरम् उच्यते। किं नाम चिदम्बरम्? प्रसिद्धभूताकाशरूप अम्बरं व्यतिरिच्य तन्नास्ति। कथं नास्ति? विशेषाभावात्। तो तर्हि किमस्ति चिदम्बरम्? ये वादिना आशङ्क्यते किं नाम चिदम्बरम्, किमिदं चिदम्बरम्? चिदम्बरं व्याख्याति श्रीकण्ठाचार्यः निखिलजगदण्डषण्डबुद्बुद्निकुरम्ब जलधिस्थानीया परमप्रकृतिरूपा परमशक्तिर्हि चिदम्बरम् उच्यते। तो इत्याकाशः प्रकाशश्चिदम्बरम् उच्यते। किं नाम चिदम्बरं? नाम चिदम्बरं मूल प्रकृति एव परमशक्तिर्हि चिदम्बरम्। तत्स्वरूपं ब्रह्म आकाश शरीरम्। तस्य चिदम्बरस्य मूर्तं रूपं ब्रह्म आकाश शरीरम्। आकाश व्योमवद् व्याप्तते यथा अस्माभिः स्तूयते व्योमवद् व्याप्तदेहाय दक्षिणामूर्तये परप्रकृतित्वं चिदाकाशस्य सर्वाणि अवायवानि भूतानि आकाशादेव समुत्पद्यन्ते आकाशं प्रत्यस्तयन्ति आकाशो ह वै नामरूपयोर्निर्वहिता इत्यादि श्रुतिसिद्धम्। सत्यात्म सत्तारूपं प्राणारामं प्राणसकलाधारभूता चिदम्बर प्रकृतिरुच्यते। अत्र चिदम्बरः प्रकृति अस्य मते चिदम्बर यथा अस्माभिः चिदम्बरः इति चिदम्बर इति शिवपर्यायः मन्यते। शिवपर्यायः क्षेत्रमपि वर्तते चिदम्बरं चिदम्बरम् इति। यद् श्रीकण्ठाचार्य मते चिदम्बरं परप्रकृतिरूपा परमशक्तिर्हि चिदम्बरम्। चिदम्बर प्रकृतिरुच्यते। अत्र चिदम्बर शक्तिरुच्यते। चिदम्बरः हि नाम शक्तिः। चिदम्बर प्रकृतिरुच्यते अथवा शक्ति। पाठान्तरे शक्तिः स्वरूपभूतायां तस्याम् आरामो यस्य तत् प्राणारामम्। मन आनन्दं प्राणारामं मन आनन्दम् इति वर्तते उपनिषदि। तत्र सत्यात्म आराम इति प्राणाराम सत्यात्म मन आनन्दं मनसि एव आनन्दो यस्य न बाह्यकरणो तन्मन आनन्दम्। ये बाह्यकरणादि यत् विषय किं सृक्चन्दनमनितादि विषयेन्द्रियकरणसन्निकर्षजन्यम् आनन्दम् अस्य नास्ति, किन्तु मनसा एव। मनसा आनन्द आत्मक्रीडाः आत्मरतिः आत्ममिथुनः इत्यादिवत् एकस्यापि भूत ये जीवन्मुक्त विषये न चास्य सर्वभूतेषु कश्चिदर्थव्युपाश्रयः। तो स्वसंविदाकारतया स्वप्रकाशात्मत्वेन तस्य आनन्दं भवति। न बाह्यकरणे तन्मन आनन्दम् अत्रापि आनन्द इति चिदम्बर प्रकृतिरुच्यते। एका आकाश चिदम्बरः प्रकृतिः आनन्द अपि प्रकृतिः। ये त्वां विश्वमाहुरपरे वयम् एकस्य वर्तते। तो आकाशः भी प्रकृतिः पराशक्तिः मूल प्रकृति आकाशः चिदम्बरम् अपि प्रकृतिः आकाशः अन्यः चिदम्बर प्रकृतिः स्वरूपभूतायां तस्यारामो ये प्राण आ गया आनन्दः अपि प्रकृतिः। आनन्दः अपि अत्रापि आनन्द इति चिदम्बर प्रकृतिरुच्यते। चिदम्बर प्रकृतिः शक्तिः आनन्द अपि चिदम्बर प्रकृतिः। तया च श्रूयते को हि एवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात्। तो आकाशः आनन्द इति आकाश एव आनन्दः। कथम् आनन्दः यदि उभयोः शक्तिवाच्यत्वं परमप्रकृतिरूप परमशक्तिरूप परमशक्तिर्हि चिदम्बरं परमशक्तिर्हि आनन्दः। शांति समृद्धं शिवता संपन्नम अमृतम अनादिमुक्तम। अत्र सच्चिदानंद रूप परमाकाश रूपम ब्रह्म स्वरूपानंदम मनसैवानुभवति बाह्यकरण निरपेक्षम इति सिद्धम। ये के बहुता ये स्मर्यते जी
दिवाकर जी, रामायणस्य कश्चित् चौपाई वर्तते, बिनु पग चलई सुनई बिनु काना, बिनु कर कर्म करई विधि नाना। न स्मर्यते? तो अत्र तद् न तु बाह्यकरणनिरपेक्षं मनसैवानुभवति। तत्र सिद्धं मन आनन्दम् इत्यनेन मन एव आनन्दम्, आनन्दम् आकाश एव आनन्दम्, आकाशः चिदम्बरम्। किं चिदम्बरं नाम? परप्रकृतिरूपा परमशक्तिः चिदम्बरम्। इदमेव ज्ञापकं ब्रह्मभावमापन्नानां मुक्तानां निर्तिशयस्वरूपानन्दानुभव साधनं बाह्यकरणनिरपेक्षमन्तःकरणम् अस्ति इति। अत्र मुक्तानां निर्तिशयस्वरूपानन्दानुभव ब्रह्मभावम् इदमेव ज्ञापकं यत् मनसः ब्रह्मभावमापन्नानां मुक्तानां निर्तिशयस्वरूपानन्दानुभव साधनं बाह्यकरणनिरपेक्षम् अन्तःकरणमस्ति। तो ये बाह्यकरणानपेक्षेनैव जीवन्मुक्ताः किं कुर्वन्ति? ते स्वे इदमेव लिंगं मुक्तानाम् ईश्वरस्य च मनोविशेषो अस्ति इत्यत्र। तो मुक्तानाम् और ईश्वरस्य यद् मनः भवति तद् मनस्तत्त्वं लौकिकानाम् इव मनःषष्ठानि इन्द्रियाणि यद्वा चक्षु कर्णेन्द्रियादि संयोगेन तत्तद् विषयग्रहणहेतुः तन्मनः संकल्पविकल्पात्मकः मनः तन्न भवति। येषां मुक्तानां और परमेश्वरस्य। अत्र श्री भाष्यकारेण केवलं मुक्तानां ब्रह्मभावमापन्नानां मुक्तानां ये ज्ञापकं निरतेशस्वरूपानन्दानुभव साधनं बाह्यकरणनिरपेक्षमन्तःकरणम् अस्ति। तो येषामपि बाह्यकरणनिरपेक्षम् अन्तःकरणं भवति मुक्तानाम्। अतो बाह्यकरणनिरपेक्षेणैव शुद्धबोधशक्तिरूपेण मनसा स्वरूपानन्दम् अनन्तम् अद्भुवद् ब्रह्म नित्यतृप्तम्। अवत्र ब्रह्मणः ये पुराणेन प्रतिज्ञातं भाष्यकारेण अस्य ग्रन्थस्य अर्थात् मम मतानुसारी अस्य ग्रन्थस्य प्रतिपाद्यं भवति सगुणब्रह्म प्रतिपादकः। सगुणं ब्रह्म। अतैव सगुणं ब्रह्म नित्यतृप्त नित्य सर्वज्ञ नित्यतृप्त किम् अनादिप्रबुद्ध और किं भवति चतुर्थ किम् अनादिप्रबुद्ध ऐश्वर्यं नित्यम् अलुप्तदृक्शक्तिधामत्वम्। एवं पंचकृत्यानां पंचभिः समन्वये कृते सति ब्रह्मणि एव एतानि सिद्ध्यन्ति इति। एतावता ये अस्य आनन्दस्य आकाशस्य आनन्दाकाशयोः मनः ये मनसा अस्माकं भाष्ये तु मनसे वेदमाप्तव्यम् इत्यस्य मनसा गुरुशास्त्र संस्कृतेन मनसा इदमाप्तव्यम् एवं लिखितम्। किन्तु अत्र जीवन्मुक्तानाम् ईश्वरस्य च यन्मनः भवति तदेवं विधा भवति। ओम नमो अमरधाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे दक्षिणा